గట్టిగానండి శంకరం झटपट मज्झट मत्पट अन्य झटपट मद्धोताय क्षत्र्यम्बकस्त्रिपुरजयः पूर्णमायुर्वशिवं दधातु ॐ शतं जीव शरदो शतं मरुतयेना वर्धयन्ते शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रियायुः सेवेन्द्रिये प्रतिष्ठते मनोवाञ्छा फलसिद्धिरस्तु मनोवाञ्छा फलसिद्धिरस्तु आचरित पूजा परिपूर्णता फलसिद्धिरस्तु चण्डी हवन साफल्यता फलसिद्धिरस्तु यजमानस्य उद्योगे व्यापारे दिनदिनाभिवृद्धिरस्तु यजमानस्य चिरञ्जीवीनां सकल विद्या बुद्धि प्राप्तिरस्तु गुरुलिंग जंगमान प्राप्तिरस्तु काशी विशालाक्षि अन्नपूर्णा समेत विश्वनाथ स्वामी संपूर्ण करुणा कटाक्ष वीक्षणवल्लभस्तु काशी जगद्गुरु चंद्रशेखर शिवाचार्य महास्वामी संपूर्ण अनुग्रह फल सिद्धिरस्तु शतमानं भवति शतायुः पुरुषः शतेन्द्रिय सेवेन्द्रिये प्रतिष्ठते అట్లే కూర్చోండి ఒక ఫోటో తీసుకోండి